गुर्ब्रह्म गुरष्णु गुरुर्देव साक्षात् गुर तस्मै श्री गुरवे नमः ॐ शुक्लां ब्रह्मविचारसारपरमाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् ॐ सरस्वत्यै नमः कमलेभ्यो नमः ॐ गणेशाय नमः अथ ऋषिपञ्चमी प्रारम्भः ेबभूनि च साम्प्रतं मिल्यद चक्ष्व व्रतं पापप्रणाशनं श्रीकृष्ण उवाच अथान्यदपि राजेन्द्र पञ्चमी मृषिसंहितां कथयिष्यामि यत् कृत्वा नारी पापात् विमुच्यते युधिष्ठिरौ वाच किदृशि पञ्चमी कृष्ण कथं च ऋषिसंहिता मुच्यते कस्मान् नारी यदुकुलोद्भव पापानि च बहून्यत्र विद्यन्ते किल केशव कथं वा ऋषि पञ्चम्यां नारी कस्माद विमुच्यते श्रीकृष्ण उवाच अज्ञानाज्ज्ञानतो वापि स्त्री जाता रजस्वला दुष्टा स्पृशति भाण्डानि गृहकर्माणि सारता प्राप्नोति सा महत् पापं सत्यं सा नरकम्

त्यां तु चतुर्धा चतुर्मुख प्राचिपद्राज राजेन्द्र चतुः वैतदार्थिवरी उत्सार्या च प्रयत्नतः ब्रह्मणः शासनात् पार्थ चातुर्वर्णेन सर्वदा प्रथमे ह नारी द्वितीये ब्रह्मी तृतीये रजकी प्रोक्ता चतुर्थे ह निशुध्यति तो वापी जातम संपर्क बातकम तत्पयाथम वही कार्येय ऋषि पंचमी सर्व सर्वप्रशमिनी सर्वोपद्रव विनाशिनी ब्रह्म क्षत्रिया शूद्रै स्त्री कार्या अत्रार्थे यत्पुरा वृत्तं प्रवक्ष्यामि कथानकं कृतयुगे राजर्षिश्चातुमित्रो नाम राजेन्द्र सर्वभूतहिते रतः कृषिवृत्या समासीनः कुटुम्बपरिपालकः तस्य भार्या सती साद्विपतिसेवापरायणा जयश्री नाम बहुहृत्यसुरिजना बहुभृत्या

यां शासुनिता भृशं बलिवर्दमुपादमब्रवीत् बुभुक्षिताद्यो प्राप्तं च्युधा मां बाधतेष उच्छिष्टमपि नो ददौ पायसान् पपाताद्यं सर्पसम्भवम् मया विचिन्त्य मनसा मरिष्यन्ति बिजोत्तमाः सम्पृष्टं पायसं गत्वा मधुवा सन्ताडिता भृशम् दुःखितं तेन मे गात्रं कटिर्भग्ना करोमि किं तदुपराः स चानडुवान् भद्रे ते पापसङ्ग्रहम् किं करोमि ह शक्तुहं भारवाह त्वमागतः मया च आत्मनः क्षेत्रे वाहितं सकलं दिनं ताडितश्चात्मजेनाहं मुखं बध्वासितः वृथाश्राम् कृतं तेन जाताद्य मम कष्टता श्रीकृष्ण उवाच तयोः संवदतो रेवं मातापित्रोश्च भारत श्रुत्वा पुत्रस्तथा वाक्यं यदुक्तं च तदोभयोः पितरौतो विदित्वा तु दत्तवान् सुमतिस्तदा तस्यां रजन्यां तत्कादे ददौतस्य च भोजनम् तदा सन्तप्तवान् पुत्रो ज्ञात्वा अवस्थां तथा तयोः मातापित्रोऽस्तु राजेन्द्र तदा सो प्रस्थितो वनम् ज्ञातुमिच्छामि वै कष्टमिति निश्चित्य भारत तत्र गत्वा ज्ञानवृद्धानिशीन् परमधार्मिकान् प्रणिपत्या प्रविद्वाक्यम् इतां चैव यदा तयोः सुमतिरुवाच कथयध्वं महाभागाः प्रश्नमेकं समाहिताः

पितापि स्पर्शदोषेण बलिवर्दो बभूवः एतयोर्मक्तिकामार्थं कुरु त्वं ऋषिपञ्चमीं भार्यया सह त्वं सप्तान् ऋषिं सम्पूज्यव्रतं तत्र सप्तवर्षं विधानतः अन्ते चोद्यापनं कुर्यात् विवर्धितः शाकाहारस्तु कर्तव्यो नीवारैः श्यामकैस्तथा तथा कन्दैर्वा फलमूलैर्वालैः कृष्टं न भक्षयेत् आगता भाद्रमासस्य शुक्लपक्षस्य तस्यां

samahiitasita. <laughs> <laughs> <laughs>

र्यः श्रद्धयान्वितः व्रतं तु ऋषिपञ्चम्यां सर्वपापविनाशनं कृत्वा सर्वं यथोक्तं च मातापितृः फलं ददौ व्रतपुण्यप्रभावेण माता, माता तस्य स्वयोनितः

ऋषिपञ्चमी कथा समाप्तम् ॐ कृष्णाय वासुदेवाय हरे परमात्मने प्रणपकृशनाशाय गोविन्दाय नमो नमः तत्सत् न म श्रीकृष्णार्पणमस्तु ॐ यदक्षर पदभ्रष्टं मात्राहीनं चेद्भवेत् तत्सर्वं क्षम्यतां देवा प्रसीदपरमेश्वर श्रीकृष्णार्पणमस्तु हरिः ॐ तत्सत्